निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजे हराममद्वयम्। सहस्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृति निरामयं भजे हराममद्वयम्। निशप्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजे हराममद्वयम्। भवाब्धिपोतरूपकं ह्यशोषदेहकल्पितं गुणाकरं कृपाकरं भजे हराममद्वयम्।